स्वकरकलितमुद्रा वेदपाशाक्षमालां स्फटिकरजतमुक्ता गौरमीशं नमामि। एकविंशोऽधिकारः। जी जी स्वामी। 51 श्लोकः। त्रितत्वजा एवं उक्तेन विधिना मंत्रा सर्वे त्रितत्वजा। त्रितत्वम् इत्यनेन अस्मिन् तन्त्रे शिवशक्ति आत्मा इति लिखितम्। आत्मा मन्ये आत्मा इति इत्यनेन नरस्य ग्रहणं स्यात्। यथा त्रिकशास्त्रे शिवशक्ति नरः भवति तद्वत् इहापि शिवशक्ति आत्मा इति उक्ते सति मंत्राः एवं उक्तेन कः श्लोकः 50तमः 51 अकामतः सजेद सर्वः शक्त्या सर्वं चराचरम्। अत्र उपादानम् अत्र वेदान्तेषु इव अभिन्न निमित्त उपादानं न भवति। उपादान कारणं शक्तिर्भवति, निमित्त कारणं परमशिवः भवति। एवं उक्तेन विधिना मंत्रा सर्वे त्रितत्वजाः शिवाख्या शक्तिरूपाश्च तदैव आत्मस्वरूपकाः। त्रितत्वाः शिवतत्वं, शक्तितत्वं और आत्मतत्वं। त्रिस्वभावा समुद्दिष्टा सर्वत्र बलिशालिनः भवन्ति सर्वदा सर्वे सर्वगा सर्वरूपिणः। यतः उक्तदृशा परमशिव एव स्वभित्तो स्वशक्त्या विश्वम् आभासयति ततो मंत्रास्त्रिषु सदाशिवादितत्वेषु जायन्ते शिवाद्याख्याः शिवादिस्वभावाश्च तथैव सर्वसामर्थ्यादियुक्ताः न तु मुग्धधियः न तु यथा मुग्धधियः। मुग्धबुद्धीनां यथा वचांसि भवन्ति तद्वद् ये परमेश्वरात् शिवतत्त्वात् त्रिविधा मंत्राः त्रिषु शिवादितत्वेषु जायन्ते। मंत्राणाम् उद्गमः कुतस्मात् भवति? शिवात्, शक्त्या, आत्मना। अतएव इमे वीर्याः अर्थात् सामर्थ्यादियुक्ताः भवन्ति। अन्यत्र मंत्रः यत् मुग्ध बालमुग्धादीनां यत् वचांसि भवन्ति तद्वद् मंत्राः न भवन्ति। एकशिवोऽधिकारी तत्शक्तिश्चाप्यतो न तौ शक्तौ बहुधा स्थातुं यद्वा चैतन्य विना कृतौ विकारित्वात्। ये नादकारिका नाम एकः ग्रन्थः वर्तते। ततः उदाहरितम् एकः शिवो अविकारी तत् शक्तिश्च अप्यतौ न तौ शक्तौ बहुधा स्थातुं यद्वा चैतन्य विना कृतौ विकारित्वात्। शिव स्वातंत्र्य परामृश्य अणुवपेक्षत्वमेव मंत्राणाम् आहो। शिवस्य स्वातंत्र्य परामृश्य अणुवपेक्षत्वं मंत्राः शिवस्य शिवो अविकारी एकः शिवो अविकारी तत्शक्तिश्च अप्यतौ न तौ शक्तौ बहुधा स्थातुं यद्वा चैतन्य विना कृतो विकारित्वात्। अस्य अर्थः हिन्द्याम् अनुवादः नास्ति। शिवः अद्वयः अविकारी, शक्तिश्च तद्वत् तद्वया अविकारिणी। अतः उभौ एक समानरूपतया भेदरूपेण उभयोः स्थितिः न संभवति। यदि ते विकारिणः यदि विकारित्वं तर्हि तस्य चैतन्याभावः। येषां काचित् युक्तिर्भवति यदि विकारित्वे सति परिणामित्वे सति चैतन्याभावः भवति। जडत्वं यतोहि जड एव येषां मते जड एव विकारी भवति। शिवो यनादिमान् धाम शाश्वत प्रथमो जलः इच्छया च यदा देवी प्रसरत्य विलंबितः सा शक्तिः परमा सूक्ष्मा हुन्मना शिवरूपिणी अस्तित्वमात्रमापन्नं क्षोभ्यं क्षोभयति यदा समनासो विनिर्दिष्टा शक्तिः सर्वाध्वर्तिनी क्रोडीकरोति या विश्वं संहृत्य सृजते पुनः। तो सा शक्ति ही शिवा अविनाभावभूता और अविकारी सा तयोः शिवः अनादिमान् धाम शाश्वतः प्रथमः अचलः येषां व्याख्या पूर्वं जातम्। इच्छया च यदा देवी प्रसरति अविलंबितः यदानीम् इच्छा शक्त्याः शवलिताः
तदानीं तस्य प्रसरः भवति, अर्थात् इच्छाशक्तिः इदानीम् उच्छूनतां प्राप्नोति तदानीं तस्य प्रसरोन्मुख्यं भवति। तस्याः इच्छाशक्तिः, सा शक्तिः परमा सूक्ष्मा, सा शक्तिः नाम इच्छाशक्तिः परमा सूक्ष्मा उन्मना शिवरूपिणी इच्छाशक्तिः। अस्तित्वमात्रमात्मानं क्षोभ्यं क्षोभयति, यदा यत्किमपि क्षोभ्यं भवति तं क्षोभयति, इदानीं क्षोभयति समनासो विनिर्दिष्टा। ततः पूर्वम् उन्मना भवति, उन्मना सूक्ष्मा उन्मना शिवरूपिणी। यदानीं सा क्षोभ्यं क्षोभयति तदानीं समना इति समना पदवीं प्रविशति। समना प्रसरत्यविलंबिता सा शक्ति परमा सूक्ष्मा उन्मना शिवरूपिणी समनासो विनिर्दिष्टा शक्ति सर्वाध्वर्तिनी। ये षट् प्रकाशाद्व विमर्शाद्वेषु अनुगताः एतान् प्रकाशाद्व विमर्शाद्वं व्याप्य स्थिता सा शक्तिः यदानीं विश्वं क्रोडीकरोति तदनन्तरं संहृत्य सृजति पुनः, तदनन्तरं विश्वं पुनः सृजति। तर्हि पंचकृत्ये सातत्यम् इच्छन्ति आगमिका। कुंडलाख्या महाशक्तिस्तृतीयाम् अपि उपचर्यते। ए बालक, बालक ये किंचित ये दिया कॉपी दिया। कुंडलाख्या महाशक्तिः तृतीयाम् उपचर्यते। तृतीया शक्तिः कुंडलाख्या, कुंडला शक्ति अर्थात कुंडलिनी शक्तिः भवति शून्य बहिष्कृत पारवश्य आत्मताख्यापनेन व्यापिनी। शून्य बहिष्कृत पारवश्य आत्मख्यापनेन आत्मताख्यापनेन अंतः शून्य बहिष्कृत अंत अभ्यंतरे यत् शून्यत्वेन स्थिता तया यदानीं सा शून्यता अंतः शून्यं यदानीं बहिर्भावं प्राप्नोति तदानीं पारवश्यतात्मता आत्मनः पारवश्यात्मता ख्यापनेन व्यापिनी। पुरा तस्य शून्य अभ्यंतरे शून्ये व्याप्य व्यापक विभागः न भवति। उपचर्यते सैव इत्थं व्यवह्रियते। कुंडलाख्या महाशक्तिः तृतीयापि उपचर्यते। सा च एषोन्मनाख्या शक्तिः समस्त भावाभाव सूत्रणात् भावाभाव सामान्य अवभासात्म समना व्यापिनी शक्तिरूपतया स्फुरिता सैव वाच्यवाचकात्मशाक्तरूपं विश्वम् अवविभासयिषुः। सा शक्तिः वाच्यवाचकात्मशाक्तरूपं, ये शाक्तरूपं पुरा वाच्य शक्तिरेव वाच्यवाचकत्वं पुरा मीमांसितम्। क्रोडीकृत वाच्यस्पंद वाचक सामान्य नादरूपतया प्रथमं स्पंदता। सा कुंडली शक्ति, कुंडलाख्या शक्ति क्रोडीकृत वाच्य स्पंद वाचक सामान्य नाद रूपतया वाच्य रूप स्पंद और सामान्य नाद रूपम क्रोडीकृत्य स्वस्मिन् अंतर्भाव्य यत् अस्याः प्रथमं स्पंदनं भवति ध्वनिरूपः। तत् ध्वनिरूपो यदा स्फोटस्त्वदृष्टात् शिवविग्रहात् प्रसरति अतिवेगेन ध्वनिना पूरयन् जगत्। सनादो देवदेवेशा प्रोक्तश्चैव सदाशिवः। अत्र नादः सदाशिवात्मकत्वं नादस्य प्रोक्तम्। सा एव शक्तिः इदानीं वाच्यवाचक स्पंदं क्रोडीकृत्य और सामान्य नादरूपतया विलसति। तदानीं स ध्वनिरूपः स्फोटस्तु अदृष्टात् शिवविग्रहात्। तदानीं यदा स्फोटः अतिवेगेन प्रसरति, ये स्फोटाख्य पदवाक्य पदस्फोट वाक्यस्फोट पदवाक्यस्फोट अखंड पदवाक्यस्फोट इत्यादि रीत्या ये स्फोटेन अतिवेगेन स्फुरति ध्वनिना पूरयन् जगत्। शब्दात्मना यद् शब्दस्य ध्वनिना नादात्मना संपूर्णं जगतीं पूरयति। तो स नादः देवदेवेश प्रोक्तश्चैव सदाशिव।
स एव नादः तृतीयावस्थायां ये महाशक्ति तृतीयाप्युपचर्यते तृतीया शक्तिम शिवम अपेक्ष्य द्वितीया शक्ति तृतीया सदाशिवः सा एव शक्तिः नादः स एव नादः देवदेवेशः सदाशिवः इति उच्यते। स्पष्टं भवति न वा? जी जी स्वामी चरण। ध्वनिना घण्टानुरणनरूपेण नादान्तेन जगद्विश्वम् आपूरयन् आमर्शनेन आत्मसात् कुर्वन्। ध्वनिना यथा दीर्घघण्टानिनादः भवति तेन सम्पूर्णं विश्वं व्याप्तं भवति। नादात्मना विश्वं पूरितं भवति। तद्वत् घण्टायाः अनुरणनरूपेण नादान्तेन जगत् विश्वम् आपूरयन् आमर्शनेन आत्मसात् करोति नादः। यदि सदाशिवः नादात्मा प्रोक्तं सदाशिवे स्वकलान्ते लीयते सचराचरम् संपूर्णं चराचरं तस्मिन् लीयते इत्येव विश्वस्य आत्मसात्करणम्। स एव नादभट्टारको अकृतक अहंता इदंता समानाधिकरण्य विमर्शात्मक परचित प्रकाश रूपः इति नादः। स एव नादभट्टारकः पुरा प्रोक्तः सदाशिवः स अहंता इदंता समानाधिकरण्य विमर्शात्मक समधृत तुला पुटन्यायेन इदंता अहंता उभयोः समानत्वेन याव स्थितिर्भवति विमर्शात्मक परचित प्रकाश रूपः नादः। अर्थात नादः ध्वन्यात्मकस्य नादस्य प्रकाशात्मना अभेद विपेक्षया एवं प्रोक्तम्। सदाशिवेति समानाधिकरण्यता करण्य उक्तेराशयः। समानाधिकरण्यं कथं प्रोक्तं? यतो हि सदाशिव इति समानाधिकरणं यत् प्रोक्तं समानाधिकरण्य विमर्शात्मक परचित प्रकाश रूपः तत् समानाधिकरण्यं किमर्थं प्रोक्तं? यतो हि सदाशिवः प्रसरति इत्युक्त्या परवाक् शक्तिरेव पारमेश्वरी एवं स्फुरति इति आदिशत। अत्र च नादान्तो अपि अनुप्रविष्टः। तो नादः भवति तदनन्तरं नादान्तः भवति। ध्वनिरध्वगतो यत्र विश्राम्यत्यनिरोधितः निरोधिनी इति विख्याता सर्वदेव निरोधिका। इदानीं ये तृतीयः सदाशिवः नादात्मना तस्य ईषत् ध्वनेः ध्वनिः अध्वगतो शेषव्यापको अशेषव्यापको अनिरोधितो अनाहतो नादभट्टारको यत्र विश्राम्यति स्वव्याप्तिनिमज्जनेन अधरव्याप्तिम् उन्मज्जयति सा निरोधाख्या मंत्रकला विख्याता। तदनन्तरं नादस्य यत्र विश्रान्तिर्भवति तस्य नाम निरोधिनी। रोधिनी वा अत्र निरोधिनी इति शैवागमेषु अस्मदादीनां क्रमे रोधिनी इति बिन्दु एव रोधिनी कला। सा निरोधिनी निरोधिकाख्या मंत्रकला विख्याता। सा कीदृशी निरोधिनी? सर्वेषां ब्रह्मादिदेवानां निरोधिका ऊर्ध्वव्याप्त्याधारिका यथोक्तं श्री स्वच्छन्दे। तस्य निरोधिका नाम किं भवति? अत्र अस्माकं क्रमेपि या देव्याः सन्ति रोधिनी इति कलायां देवी भागवते आसां बहु आर्भट्या आसां निरूपणं कृतम् अस्ति। इदानीं ब्रह्मा विष्णुः रुद्राः भगवत्याः दर्शनार्थं मणिद्वीपं गच्छन्ति। तदानीं ये रोधिनी कला अनंगमेखला अनंगमदना भुवनपाला अतीव उग्रस्वभावा दंडकंचुकी हस्ताः तान् निसारयन्ति। क्यों जी दिवाकर जी? जी स्वामी चरण। रोधिनी कला पौराणिकेषु देवी भागवतादौ एवं निरूपिताः सन्ति। निरोधयन्ति ब्रह्मादे। ब्रह्मा कथयति भवत्या न ज्ञायते अहम साक्षात् जगत्कर्ता ब्रह्मा असौ विष्णु असौ रुद्रः अस्माकं रोधिका भवति का नाम? दूसरा कथयति रोधिनी कलायाः एका शक्तिः कथयति
कि अत्र तु कोटिशः अर्बुद खर्बुदशः ब्रह्माण्ड जाताः सन्ति। तो भवन्तः कस्य ब्रह्माण्डस्य ब्रह्मादयः? जी जी ब्रह्माण्ड बुद्बुद कदम्बक संकुलोऽयं मायो दधिर्विविध दुःख तरंगमाल्यम आश्चर्यमम्ब झटिति प्रलयं प्रयाति त्वध्यान संतति महाबड़वा मुखाग्न। तदानीमो ब्रह्मा कथयति अहं कृष्णिगर्भ ब्रह्माण्डस्य ब्रह्मा अस्मि। कृष्णिगर्भ ब्रह्मास्माकं यः ब्रह्माण्ड वर्तते तस्मिन् कृष्णिगर्भ ब्रह्माण्डस्य विरजा नद्यां कोटिशार्बुद खर्बुदशाः बुद्बुदायमाना ब्रह्माण्ड एकैकस्य ब्रह्माण्डस्य असंख्याका ब्रह्मा सन्ति, असंख्याका रुद्रा, असंख्याका तत्सर्वम् आभिः नाद निरोधिका मंत्रकला कलया सर्वे इमे निवार्यन्ते। ब्रह्मादिदेवानां निरोधिका ऊर्ध्वव्याप्त्या धारिका यथोक्तं श्रीसूक्ते निरोधयति या देवान् ब्रह्मादेश सुरादिवे निरोधिकेति साख्याता इति प्रोक्तं स्वच्छन्दतन्त्रे। परमशिवा भेदाख्यातिरेव ब्रह्मादेर निरोधः। अत्र निरोध इति पदेन परमशिवस्य निरोधः प्रसिद्धो अर्थः निरोधस्य निवारणं। मणिद्वीपे प्रवेष्टुं न शक्नुवन्ति। अत्र परमशिवाभेदाख्यातिरेव ब्रह्मादेर निरोधः। तो परमशिवेन ऐक्यं यदानीम् आत्मनः विवृशन्ति, आत्मनः स्वातन्त्र्येण ब्रह्मभावः विष्णुभावः रुद्रभावः यदानीं न विवृशन्ति इत्येव एतेषां निरोधः। ब्रह्मादिभावस्य निरोधः। निरुद्धस्य महेशत्वं महिमानः प्रवर्तते असंख्यातास्तु कोट्यो वै मंत्राणां तत्र संस्थिताः। निरुद्धस्य एवं ये आभिः निरोधिनी देवतायाः या मंत्रकलाः सन्ति ताभिर्निरुद्धाः तेषां महेशत्वमहिमा न प्रवर्तते। ते तर्ह्येव निरुद्धा यतो हि ते आत्मनः शिवत्वं न जानन्ति। असंख्यातास्तु कोट्यो वै मंत्राणां तत्र संस्थिता लभन्ते तत्प्रविष्टा वै सबिन्दुश्चेश्वर स्मृतः। तो तत्र यदि यदानीं ते ब्रह्मादीनामपि तत्र गतिः नास्ति। केवलं तत्र ये निरोधिका पदं ये योगिनः प्रविशन्ति ते तदेव लभ्यन्ते। न ऊर्ध्वं भेदव्याप्तिं तद इत्यावृत्त्या योज्यम्। याचेयं ध्वनिमात्रात्मनादान्त व्याप्ति निरोधिकाख्या मांत्री कला। यह निरोधिनी रूप या मांत्री मंत्र से कला भवति। यदा सदाशिवामृतं मूर्ध्नि पतति सृष्टि कारणम आप्यायस्तु भवेत् तेन सोर्धचंद्र इति स्मृतः। ये अकारस्य उकारस्य चंडीपाठे भी आयाति अर्धमात्रा स्थिता नित्या यानुच्चार्या विशेषता। तो ये अर्धमात्रा भवति, अर्धमात्रा एव अत्र निरोधिनी कला भवति। अर्धचंद्र तस्य अर्ध यदि लिप्यक्षरे अर्धचंद्राकृति तस्य मध्ये बिंदुः दीयते स बिंदुरेव रोधिनी। अस्माकं क्रमे रोधिनी इति कथ्यते, एतेषां मते निरोधिनी इति नामधेया। जी जी निरोधिके इति साख्याता इति परमशिवाभेदाख्यातिरेव परमशिव अभेद अख्यातिरेव ब्रह्मादेर निरोधः। यतो हि परमशिवेन आत्मनः अभेदभावं न विवृशन्ति इत्येव एतेषां निरोधः। अर्थात अग्रे नादनादान्त व्यापिनी शक्ति व्यापिनी इत्यादि भूमिकासु आरोहः एतेषां ब्रह्मादीनां न भवति। तत्रापि प्रोक्तम् इन्द्रः यावत् अहम् इन्द्रः देवानां राजा इत्येव जानाति तावत् सः पशुवत् स्थितः। इदानीं भगवता विरूपाक्षः इन्द्रं प्रबोधयति तदानीं स आत्मनः देवेषु किं तत्र लिखितं देवेष्वधिकारमलमपोह्य शिववद पश्यदात्मानम्। अहम इंद्रः यति अहम इंद्रः स्वर्गस्य राजा सम्राट इति अस्य यत् ऐश्वर्याख्यं मलम् आसीत् तं यावत् तन्मलम् आसीत् तावत्तु सः निरुद्धः यावत् शिववद पश्यदात्मानं। यदानीं विरूपाक्षेण भगवता प्रबोधितः तदानीं सः
शिववत् संजातः तदानीं तस्य इंद्र यत् ऐन्द्रं मलम् ऐश्वर्यं मलं तस्य अपगतम् जी तद्वद् ब्रह्मादीनामपि यावत् अभिमानं विष्णुत्वादिमानः रुद्रत्वाभिमानं तावत् ते निरुद्धा इति मन्यन्ते निरुद्धस्य महेशत्वमहिमा न प्रवर्तते असंख्यातास्तु कोट्यो वै मंत्राणां तत्र संस्थिताः यस्य देवी भागवते बहु रमणीयं अस्य दृष्टान्तं वर्तते लभन्ते जी तत्प्रविष्टा वै स बिन्दुश्चेश्वर स्मृतः तो तत्र ये प्रविष्टा निरोधिका पदम ये योगिनः प्रविष्टाः तो इतः पूर्वं तत्र बिंदु इत्यादिषु बिंदुपदे तथैवं बैन्दवी कला इति आगमे बहुवारं आवृत्तं जी स्वशिरः प्रान्तं स्वच्छायया यः लङ्घितुम् इच्छति पदा तद्वद् बैन्दवी कला भवति जी बैन्दवी कला केवलं शक्तिपातेन और गुरोः अनुग्रहेणैव उल्लङ्घयितुं शक्यते ते तत् रोधिकापदं प्रविष्टा योगिनः ते तदैव लभन्ते न ऊर्ध्वम् अभेदव्याप्तिं तदित्यावृत्या युज्य लभन्ते तत्प्रविष्टा वै सबिन्दुश्चेखरः शेखरः स्मृतः तो या ये ध्वनिमात्रात्मनादान्त व्याप्ति निरोधाख्या मान्त्री कला यदा श्रीचक्रे भी लिख्यन्ते और प्रणवस्य उत्तरवर्तिन्यः कलाः अपि भवन्ति ध्वनि मात्रात्मक ध्वनि नादान्त आदौ ध्वनि मात्रा नादः नादान्तः तदनन्तरं व्याप्तिः अत्र व्याप्ति नादान्तयोरन्तराले शक्ति नाम एका कला भवति सा शैवागमे मन्ये न मन्यते नादान्त एव शक्तिः शक्ति व्याप्तिरेव शक्तिः पुरा प्रोक्तं शक्तिः प्रकाशाध्वं विवर्षध्वं च व्याप्नोति अतएव शक्तिः व्यापिनी शक्ति इत्यनयोर्भेदः न स्वीक्रियते यत्र निरोधिकाख्या मान्त्री कला सबिन्दुश्चेश्वर स्मृतः तस्य उपरि ये जनाः निरोधिनी कला तत्र कोटिशः मन्त्राः भवन्ति निरोधिन्यां न च निरोधिका पदा भासनमन्तरेणैव विद्वात्मतां गृह्णाति परैव शक्तिरिच्छाशक्ति व्याप्त्या समनातः शक्त्यन्तं पदम् उन्मील्य समनामारभ्य ये अत्र विपरीतं भवति समना उन्मनी समना तदनन्तरं व्यापिनी शक्तिः शक्तिपर्यन्तं पदम् उन्मील्य ज्ञानशक्तिव्याप्त्या शक्तिप्राधान्यम् उन्मीलयन्ती समस्तवाचकाभेदीनां वाचक अभेदी नादामर्षमयतां ध्वनिमात्रात्मना ध्वनिमात्रात्म नादांत व्याप्त्या भासितां निरुध्य समग्रवाच्या भेद प्रकाश रूपां स्फुट इदंता अहंतैक्य विमर्शात्मक आत्म विमर्शात्म ईश्वर रूप बिंदुआत्मतां गृह्णाति अत्र विमर्शाध्व इत्यस्मिन् उन्मनमारभ्य अस्य पदानाम् उन्मीलनं भवति सृष्टिक्रमेण आदौ उन्मना समना तदनन्तरं शक्ति व्याप्ति व्यापिनी शक्तिः तदनन्तरं शक्तिप्रधानं वाच्यवाचक अभेदरूप ध्वनिः तदनन्तरं समस्तवाच्यभेद प्रकाशरूपतां स्फुट इदन्ता अहंताया ऐक्यरूप परामर्श रूप बिंदुआत्मतां गृह्णाति न च निरोधिका पदा भासन समनन्तरमेव बिंदुआत्मतां गृह्णाति निरोधिका पदस्य आभासानन्तरमेव साक्षात् बिंदु रूपं न गृह्णाति तस्य मध्ये किं भवति अपि तु मध्ये अस्य बिंदुः और निरोधिका इत्यनयोः अन्तराले किं भवति यदा शिवामृतं मूर्ध्नि पतति सृष्टिकारणम् आप्यायस्तु भवेत् तेन सोऽर्धचन्द्र इति स्मृतः यदा शिवामृतं मूर्ध्नि पतति सृष्टिकारणं शिवामृतं तत्तेन आप्यायनं भवति तत् आप्यायनं चन्द्रमसः आप्यायकत्वं आप्यायकत्वं ओप्यायी इति धातु तर्पणार्थं भवति पूर्णार्थं शेचार्थम् आप्यायस्तु भवेत् तेन सुवर्धचन्द्र इति स्मृतः यत् लोकरूढ्या यद् शिवस्य उत्तमाङ्गे अर्धचन्द्राकृतिः यत् ध्यायते
तत् परमार्थतः अर्धचन्द्रस्य रहस्यम् एवं वर्तते। विमर्शप्रवणनादकलावाच्य संहारप्रधान स्वसत्ता निरोधेन निरोधिनी पदमुश्रित्वा समस्तवाच्य अभेद वेदनात्म बिंदुदशां सुशिक्षुः प्रथमं किंचित् उन्मज्जत वाच्य प्रधानमर्धचन्द्रदशां श्रयति इति तात्पर्यम्। नादकलायाः यदानीं विमर्श प्रवण विमर्श मुखेन नादकला वाच्य संहार प्रधान वाच्य जातं संहरति स्वसत्ता निरोधेन निरोधिनी पदम श्रुत्वा निरोधिनी पदम आश्रित्य समस्त वाच्य अभेद वेदनात्मक बिंदु दशां सुशिक्षुः बिंदुः भवति वाच्येन अभेद दशा भवति बिंदुः तादृशां बिंदुदशां सुशिक्षुः प्रथमं किंचित् उन्मज्जत वाच्य प्रधानम अर्थम श्रयति। इदानीं बिंदुदशां सृष्टुकामः नादः विमर्श प्रवण नादकला यदानीं बिंदुदशां सुशिक्षुः बिंदुदशां सृष्टुमिच्छति तदानीं सर्वादौ उन्मज्जत वाच्य प्रधानम अर्धचन्द्रदशां श्रयति। ये अर्धचन्द्र अत्र वाच्य प्रधानं भवति। पदार्थस्तु शिवस्य नादात्मनः सदाशिवनाथस्य संबंधी सृष्टिवीर्यं स्रष्टव्यस्य विश्वसत्तात्मनो बिंदोर्मूर्ध्नि पतति। ये मूर्ध्नि यदा शिवामृतं मूर्ध्नि पतति इत्यस्य रहस्यं किं? पदार्थस्तु शिवस्य नादात्मनः शिवस्य सदाशिवनाथस्य संबंधी अमृतम् अर्थात स्फुट इदंताभासात्मक सृष्टिवीर्यं शिवामृतम् सृष्टिवीर्यं सृष्टव्यस्य विश्वसत्तात्मनो बिंदोर्मूर्ध्नि पतति बिंदुदयात् प्रथमम् उन्मिषति तदा स मंत्रावयवः नादस्य नादकला तदानीं सा नादकला अर्धचन्द्र इत्युच्यते। यतः तेन आप्यायो भवेत् तद्भूमिकारूढस्य पूर्णचन्द्राकारा सृष्टिरी बिंद्वात्मा क्रियाशक्ति दशा उदयते। यावत् अर्धचन्द्राकृतिः तावत् आप्यायनं मंत्रस्य विमर्श बिंदोः तदानीं भवति इदंताभासात्मक सृष्टिवीर्यं सृष्टव्य तदानीं भवति किं भवति वाच्य तदानीं मंत्रावयवो अर्धचन्द्र इत्युच्यते। यतस्तेन आप्यायो भवेत् तद्भूमिकारूढस्य पूर्णचन्द्रकार तस्मिन् बिन्दुभूमिकायाम् आरूढस्य अर्थात् अर्धचन्द्राकारस्य नादकलायाः पूर्णचन्द्राकारा सृष्टि सा एव अर्धचन्द्राकारा पूर्णचन्द्राकारेण यदानीं तस्याः सृष्टिर्भवति बिन्दुरूपेण तदानीं सा क्रियाशक्तिदशा इति उच्यते। संहारः सर्वभूतानां च अर्धेन्दु बिन्दुपदादूर्ध्वम् आरोहतां संहारः सर्वभूतानां सृष्टिकारणमेव च मकारो यत्र वै रुद्रो वर्णसङ्घट्ट उत्तमः। अत्र उपरि उन्मनामारभ्य समना समानान्तं व्यापिनी पश्चात् शक्तिः अत्र पृथक्तया न गण्यते। नादः नादान्तः नादः अर्धेन्दुः और बिन्दुः अर्धेन्दु एव निरोधिनी वा बिन्दुः तदनन्तरं बिन्दु अर्धेन्दुः एव पूर्णचन्द्राकारतया यदानीं सृष्टुमिच्छति बिन्द्वात्मना तदानीं बिन्दोः ऊर्ध्वमारोहताम् अर्थ विपरीत रीत्या भवति। प्रक्रियादशायां विपरीतं भवति। अर्धेन्दुः पदात् ऊर्ध्वम् आरोहतां संहारः सर्वभूतानां सृष्टिकारणमेव च मकारो यत्र वै रुद्रो वर्णसङ्घट्ट उत्तमः। अर्धेन्दु बिंदु इत्यस्मात् ऊर्ध्वं भवति मकारः रुद्रः वर्णसङ्घट्टः तत्र वर्णादीनां
दीर्घ ह्रस्व वर्णनीय सत्वा इत्यादीनां वर्णानां संघट्टाः तस्मिन् मकारः भवति। अर्धचंद्र बिंदु अच्छा मकार ये स्पष्टं भवति न वा? क्यों जी दिवाकर महाभाग ये जी स्वामी चरण सम्यक् अधिगम्यते? संहारः सर्वभूतानां नादात् अधो अवरो अतां तु अर्धेन्दु व्याख्यातम निरोधिनी कला अर्धेन्दुरेव ये सर्वं ये नादकला एव अत्र व्याख्यातं। सा नाद अर्धेन्दु इदानीं पूर्णेन्दुः बुभूषति सृष्ट उन्मुखतया इदानीं पूर्ण इन्दुरूपेण बिन्द्वाकारः भवति। बिन्दुरूपेण यदा आरोहति तदानीं मकारः जायते। मकारः संहारः सर्वभूतानां सृष्टिकारणमेव च मकारो यत्र वै रुद्रो वर्णसंघट्ट उत्तम इति आहत्य एव एतेषां पाठः संगतिः भवति। तो एतावता मकार ये विपरीत क्रमेण उन्मनीमारभ्य अर्धेन्दु बिंदु इदानीं मकारः एष बिन्दुः पृथक् भावम् अवभासयत्। प्रथमं मायाश्रय पुमामर्षिं मकार रूपेण भवति। अत्र च रुद्रो अधिष्ठाता इति शेषः। रुद्रः कथं भवति? मकारवाच्यः रुद्रः अर्थात बिन्दोः अत्र यतो हि प्रक्रिया दशायां विपरीतक्रमः उन्मनीमारभ्य उपरि उपरि भवति। अत्र मकारः। ये तद् रात्रिसूक्ते किमस्ति? अर्धमात्रा स्थिता नित्या यानुच्चार्या विशेषता अस्मात् पूर्वं नहीं अस्य पूर्वं अर्धमात्रा स्थिता इत्यस्य पूर्वं विश्वेश्वरीं जगद्धात्रीं सिद्धसंहारकारिणीं अतुलां ते सप्रभो तुम स्वाहा तुम सदा तुम भी वषट्कार सुरात्मिका अर्धमात्रा स्थिता नित्या। तस्य पूर्वमेव सृष्टि स्थिति संहार कारिणी यत् प्रोक्तं तत्र मकारः संहारकारी रुद्रः। अत्र संहारः सर्वभूतानां सृष्टिकारणमेव च। अत्र शैवागमेषु ये च भूयस्यात् प्रतिमीलं संहारः सृष्टिकारणं भवति। असति संहारे सृष्टिः न भविष्यति। मकारो यत्र वै रुद्रो वर्णसंघट्ट उत्तमः येष बिन्दुः पृथक् भावम् अवभासयन् प्रथमं मायाश्रय पुमामर्षि मकार रूपेण भवति बिन्दुः। तो मकारस्य अधिष्ठाता रुद्रः इति प्रसिद्धम्। एष च मकारः प्रस्तुत प्रणवापेक्षया अकार उकाराभ्यां मंत्रांतरापेक्षया तु वर्णांतरेभ्यो अभ्युत्तम उत्कृष्टो अतिशयेन उद्गत ऊर्ध्ववर्ती च वर्णानां संघट्टो विश्रांति स्थानम्। तो ये मकारः भवति विश्रांति स्थानम्। तो माण्डुक्ये भी मकारः एवमेव परिभाष्यते। मकारे मिनोति वा यदिदं किंच मकारः तृतीया मात्रा। अत्र आगमिकापि मकारः प्रस्तुत प्रणवापेक्षया अकार उकाराभ्यां मंत्रांतरापेक्षया तो वर्णांतरेभ्यो अपि उत्तम उत्कृष्टः अतिशयेन उद्गत ऊर्ध्ववर्ती च वर्णानां संघट्टो विश्रांति स्थानम्। कः? मकारः। पिंडाक्षर संबंधिनो हि वर्णाः वाचकतां भजमाना यावत् न माया ग्रंथि उद्भेदित प्लुतोच्चार मकार ध्वनि रूपतामाविष्टा तावत् न विश्ववेद्या अविभेदी वेदनात्म बिंदु व्याप्तिम् आविशन्ति। तो ये वर्णाः वर्णानाम् अपि इदानीं सानुस्वाराः
अनुस्वारः मोनुस्वारः इति सूत्रेण मकारः अनुस्वारे एव जी खलु मकारः अनुस्वारे एव जी तो पिंडाक्षर संबंधिनो ये वर्णाः तत् तत्तत्ववाचकतां भजमाना ककारादीनां अस्मिन् किमासीत् कादिमान्तावसानग अथाद्यातिथया सर्वे किमासीत् अस्मिन् परात्रिशिकायां कादिमान्त्यावसानग तो ककारः पृथ्वी इत्यादि रीत्या यत् येषां तत्त्वानां यत् तत्त्वानां तत्त्ववाचकता यद् भवति तो तत् तत्त्ववाचकता कथं भवति माया ग्रंथि उद्भेदित प्लुतोच्चार मकार ध्वनि रूपताम आविष्टा मकारेण अर्थात अनुस्वारेण सर्वेपि तत् यदानीं यावत् वर्णाः सर्वेपि यथा सूत्रे मणिगणा इव यदि अनुस्यूता न भवन्ति माया ग्रंथिं भित्वा प्लुतोच्चार मकार ध्वनि रूपतां यावत् नाविशन्ति तावत् तेषां विश्वावेद्य अविभेदी विश्व वेद्य विश्वरूप यद् वेद्य जातं यत् विश्वे वर्तते तेन अभेदमापन्नाः वेदनात्म बिंदु व्याप्तिम् आविशन्ति तावत् न आविशन्ति तावत् बिंदु व्याप्तिं न आविशन्ति कृतान्तं च दीर्घ ह्रस्व तदवर्णनीय अवाच्य सत्ता अस्ति इत्यपि च वर्णसङ्घट्टाः एतावता मकारस्य उत्कृष्टत्वं प्रतिपादितम् मकारस्य यदा स्थितिं च लभते सोन्मुख्यं सृष्टिकारणं प्रतिष्ठाख्य उकारस्तु विष्णु साक्षात् भवत्यसौ एवमेव स नाद प्रवणतया स एव नादकला नादः यदानीं बिन्द्वात्मताम् अर्धेन्दु बिन्दु इत्यादि रीत्या मकाराक्षरवाच्यः रुद्रः भवति अर्थात संहार कृत्यं करोति तदनन्तरं यदानीं स्थिति प्राधान्येन स्थितिं भजते सोन्मुख्यं सृष्टिकारणं यदानीं स्थितिं भजति तदानीं स उकारः विष्णुः प्रतिष्ठाख्यः प्रतिष्ठाकला भवति प्रतिष्ठारूप उकारः साक्षात् विष्णुर्भवति ये अस्मिन् मृत्युञ्जय मन्त्रे ये सर्वादौ यः प्रणवः वर्तते ये सर्वं तस्य रहस्यम् अत्र प्रोक्तम् मत्स्य बलन संयोगात् गलगे मीनमाश्रिता इति मीनकुलोक्त दृश्या ये मीननाथ ये तेषां कश्चित् तन्त्रविशेषः भवति तस्मिन् मत्स्य बलन संयोगात् गलके मीनमाश्रिताः गलकूटरे कृतपदा संविद् उन्मिषन् मेयात्मक उकारात्म परामर्श रूपा उकाराख्यो मंत्रावयवा उच्यन्ते उ इत्यस्य कंठस्थानात् उच्चारणं भवति मत्स्य मत्स्य संयोगात् मत्स्य संयोगात् यथा मत्स्यः इतस्ततः तस्य चालनं भवति क्षपदब्जनेत्रं मत्स्य सदृशं तस्य गतिर्भवति मीनस्य एवं गलकोटरे उकार इति यतः उकार उच्चारणस्थाने कंठ कंठ्यं भवति उकारः कंठेन उच्चार्यते कंठेन तद्वत् तत्र माया पर्यन्तं सर्वेपि तत्त्वाः तस्मिन् प्रतिष्ठाकलायां प्रतिष्ठिताः भवन्ति मकारकलायाः संहारदशा प्राधान्यं गर्भीकृत पुमादिमायान्त तत्त्वं पुरुषम् आरभ्य मायापर्यन्तं तत्त्वसप्तकम् पुमादि पुरुषम् आरभ्य मायापर्यन्तं तत्त्वसप्तकं विद्या कला व्याप्तिरित्यादि अनुमन्तव्यम् इति शिक्षयति यदि गर्भीकृत पुमादि तत्त्वसप्तकं पुमादि पुरुष माया और विद्या राग कला काल नियति पुरुष माया
पुरुषम् आहत्य मायाम् आहत्य तत्सर्वं सप्तविधा भवन्ति, सप्ततत्त्वानि। तो एतान् स्वस्मिन् आत्मसात् कृत्वा पृथ्वीपर्यन्तानाम् आत्मसात् कृत्वा निवृत्तिस्तु तदा सर्वं निष्पन्नं प्रणवं विभुः। अकाराख्यम् एतावता उकारस्य विष्णुपदवाच्यस्य प्रतिष्ठाकलासम्बन्धिनः विवरणं जातम्। निवृत्तिस्तु यदा सर्वं निष्पन्नं प्रणवं विभुः अकाराख्यं परं धाम ब्रह्मास कमलासनः। तत्र निवृत्तिः भवति पृथ्वी संबंधी कला। निवृत्तिः यदा सर्वं निष्पन्नं प्रणवः ओंकारः तस्य अकारः भवति निवृत्तिः, स परं धाम ब्रह्मा स कमलासनः। स्पष्टम्? पृथिवी अंत तत्वसर्ग निवृत्तिः अतस्तश्च अवरोह क्रमेण एतदन्तत्वात् प्रणवस्य अकार आसमन्तात् ख्यानं तस्य तद अकाराख्यं परं धाम प्रकर्षेण नूयते। येणुस्तवने इत्यनेन नूयते, स्तूयते, अभेदेन विमृश्यते अनेन इति परं धाम इति कृत्वा प्रणवैकदेशो अपि अकारः प्रदेशोऽपि ब्रह्मणः सार्वरूप्यम् अनतिक्रान्तः। तो ब्रह्मण यथा ब्रह्मणः अकार उकार मकार इति अवयवत्वे सति अपि एकस्मिन् प्रदेशे अकारादि प्रदेशेपि तस्य सार्वरूपत्वं यावत्तु न व्यभिचरति। सार्वरूप्यम् अनतिक्रान्तः इति स्थित्या प्रणवपरधाम समानाधिकरण्येन निर्दिष्टम्। यच्च समानाधिकरण्येन पुरा आगत सदाशिवकलायाः वर्णनावसरे यच्च एतद अकारात्मरूपं तद ब्रह्मरूपवाचित्वात् सृष्टिप्रधान संवित आमर्षित्वात् हृतकमलकर्णिकारूढत्वात् च ब्रह्मा कमलासन इति उच्यते। द्वादशान्तवद् हृदोऽपि पूर्णसंवितत्वात् परमेश्वर परधाम इत्युचितैव उक्तिः। अत्र अस्मिन् तन्त्रे अन्यत्रापि हृदयम् एव तत् आद्यन्तकोटिनिभालन इति हृदयम् आरभ्य द्वादशान्तपर्यन्तं येभ्यः अस्य ध्यानं क्रियते। एतावता मन्त्रसृष्टिर्भवेदेषा शिवस्य परमात्मनः। एतावता यत् प्रोक्तम् उन्मनीमारभ्य अकारपर्यन्तं परमात्मनः शिवस्य कीदृशी सृष्टि मंत्रसृष्टिः। तो शिवः अनादिमान् कुंडलाख्या महाशक्ति इत्यन्तं शिवतत्वरूपतया नादान्तात् बिन्द्वन्तं शक्तितत्वरूपतया मकारात् अकारान्त शिवरूपतया नादम् आरभ्य बिन्दुपर्यन्तं किं भवति शक्तितत्वरूपतया। शिवतत्वरूपत्वं भवति नादम् आरभ्य बिन्दुपर्यन्तं। शक्तितत्वरूपता भवति मकारम् आरभ्य अकारपर्यन्तम्। आत्मतत्त्वात्मत्वेन मंत्रसृष्टि एतावता शिवस्य मंत्रसृष्टिः इति प्रोक्तम्। एवं परोपक्रम पश्यन्ति वाक् प्राधान्यां पराया उपक्रमः पश्यन्ति वाक् प्रधानां प्रणवात्म महामंत्र सृष्टिम् उक्त्वा मध्यमा प्राधान्येन मातृका सृष्टिम् आह। तो एतावता परायाः पराम् उपक्रम्य पश्यन्ति वाक् प्रधाना प्रणवात्म महात्म्यं महात्मरूप मंत्रसृष्टिः व्याख्याता। तदनन्तरम् इदानीं मध्यमा प्राधान्येन मातृका सृष्टिम् आह। मातृका सृष्टिः अग्रे वक्ष्यति। ततो अष्टविध भेदेन पंचाशद्वर्णरूपिणी ज्ञानशक्ति परा सूक्ष्मा मातृकान्तां विदुर्बुधाः। अष्टविभेदेन अष्टवर्ग अक च ट त प इत्यादि अष्टवर्ग भेदेन यद्वा अष्ट ध्वनिः ध्वनि ध्वन्तश्चरावश्च स्फोटाख्य शब्द एव च धूंकृति झंकृति किम् अष्टौ नादः प्रकीर्तिता। तो अत्र उभयता उपरि अस्य निरूपणं जातम्। अष्टविधभेदेन अष्टध्वन्यात्मकत्वेन यद्वा अष्टवर्गात्मकत्वेन पंचाशद्वर्णरूपिणी। अत्र वर्णरूपिणी इति विशेषणात् अष्टभेदाः
अष्टवर्गाणाम् एव तावत् तत्र अभिप्रायः। ज्ञानशक्तिः परा सूक्ष्मा मातृकां तां विदुर्विधाः। सा परा सूक्ष्मा या ज्ञानशक्तिः वर्तते सा मातृका इति पदवाच्य। प्रधानता मंतव्या। एवमपि समग्रवाच्यवाचकक्रोडीकारात् परा पूर्णावैखरीजन्य सूक्ष्मा विश्ववाच्यवाचकसूतिहेतुत्वाद् अज्ञाता माता मातृका। तो मातृका ये अज्ञातार्थे कश्चित् कन्य कश्चित् प्रत्ययविशेषः भवति, तेन मातृका इति पदम निष्पद्यते। समग्रवाच्यवाचक क्रोडीकारात् मातृकायां वाच्यं वाचकं च निगृहीतं भवति। सा परापूर्णा वैखरीजन्य श्रोत्र ग्राह्य वर्ण वैलक्षण्यात्। यत् केवलं वैखरीजन्य श्रवण षष्कुल्यां यत् शब्दः निपतति तस्मात् वैलक्षण्यं भवति। सूक्ष्मा विश्ववाचकतसूति हेतुत्वात्। अत्र श्रुतिः अपि स्थूला श्रुतिः सूक्ष्मा सूक्ष्मतमा सूक्ष्मतरा। तत्र सूक्ष्मा श्रुतिः विश्ववाच्यवाचकसूति हेतुत्वात् अज्ञाता माता मातृका। विश्ववाच्यवाचकसूति हेतुत्वात् अज्ञाता। अतः मातृकायाम् अज्ञातार्थे यत् क प्रत्ययः भवति तत् प्रत्ययः विश्ववाच्यवाचक सूति हेतुत्वात् वाच्यवाचक रूप विश्वस्य प्रसव हेतुत्वात् या स्वतः अज्ञाता। यत् किमपि ज्ञेयजातं तत्र विश्वेऽन्तर्भूतं स्वतः अज्ञाता सा माता मातृका इति पदेन उच्यते। मातृका चक्रसम्बोधः इति शिवसूत्रे लिखितं। मातृका ज्ञानशालिनः किंच एषा भगवती अभेदप्रदा। मध्यमा दशायां मातृकाणां स्थितिर्भवति। भगवती अभेदप्रधानतया परावाग्रूपा सती सा योनि सर्वमन्त्राणां सर्वत्रारणिवत् स्थिता। सा अर्थात मातृका योनिः मंत्राणां मातृका देवी किं वर्तते देवी अथर्वशीति शब्दानां ज्ञानरूपिणी ज्ञानानां चिन्मयातीता शून्यानां शून्यसाक्षिणी। सा योनि सर्वमन्त्राणां। सा मातृका परावाग्रूपा मातृका सर्वमन्त्राणां योनि। सर्वेषामेव मन्त्राणाम् इयं योनिरुदारता। परात्रिशिकायां लिखितं। सर्वत्र अरणिवत् स्थितः। अरणिवत् यथा अग्निः सर्वत्र व्यापकः किन्तु अरणिः मन्थनेनैव उत्पद्यते तद्वत् सर्वव्यापकत्वम् अरणिवत् स्थिताः। गुह्या गृह्णाति प्रणवः सर्वकलाभिः कलयेत् शिवम् इत्यादि अकारश्च उकारश्च इति वक्ष्यमाणस्थित्या समुच्चारय द्वादशान्तात् हृदन्तम् उक्तयुक्त्या तत्तत् स्थान परिशीलनेन अवरोहयेत शिवामृतेन विश्वम् आप्लाव्य अशेषक्रोडीकारी मातृका प्रसर प्रथमांकुर कल्पाकार विमर्शात् अनुत्तरां भूमिं सृष्ट्वा परामृत सेक संस्कारतः आपादित महायज्ञाहुति योग्य भावं तदेव विश्वं द्वितीय बीजम् आमर्षेण परधामनि हुत्वा सोमात्मनि ऊर्ध्वाधर समग्र सृष्टि संहार सामरस्य सतत्वे उन्मना परमशिव भेदा अभेदमयी प्रकाशानंद स्वरूपे स्वधामनि तृतीय बीजे स्थित्या विश्राम्येद इत्याह। अत्र प्रथम द्वितीय बीज और तृतीय बीज इत्यनेन मन्ये जूम और सह अमृत बीजम इत्येव विपरीतं भविष्यति। कथं दिवाकर महाभाग? जी जी स्वामी। शिवामृतेन विश्वम् आप्या ये स्पष्टं जातं। परामृत शेग संस्कारात् आपादित महायज्ञाहुति योग्य भावम्
ये परामृतेन यथा ये हविष्यादिकं प्रोक्षणादिभिः संस्क्रियन्ते तद्वत् परमशिव परामृतेन अभिषेकः अभिषिच्य तेन महायज्ञाहुति योग्य भावं प्राप्यते और तदेव विश्वं द्वितीय बीजोच्चारामर्षेण द्वितीय बीज जूम इति आदौ प्रणवः ओंकारः व्याख्यातः तदनन्तरं जूम इति बीजस्य उच्चार आमर्षेण परधाम्नि हुत्वा अग्निशोमात्म अग्नि ऊर्ध्वाधर समग्र सृष्टि महासंहार सामरस्य तत्वे उन्मना परमशिवा भेदमयी प्रकाशानंद स्वरूपे स्वधामनि तृतीय बीजे स्थित्या तृतीय बीजम सह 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 विश्राम्येत इत्याह जुहोति वीर्यमतुलम अमृतम सृष्टि संयुतम तेनासो देवदेवेशो यमृतेशः परापरः यतो हि अतुलम अमृतम बीजम सृष्टि संयुतम बीजम जुहोति तेन देवदेवेशः अमृतेशः परः अपरः प्रणवस्यापि प्रणवश्चापर स्मृतः तो परत्वमपि अपरत्वमपि अस्य अमृतेशस्य मृत्युजिद्भट्टार नेत्रनाथस्य एव मृत्योरुत्तारयेद्यस्मात् मृत्युजित्तेन उच्यते हे अपरत्वात् अपरत्वात् मृत्योः परं पारं नयति अतएव अस्य मृत्युजित् इति नाम। तो मृत्युजित् भैरवः मृत्युजित् और मृत्युजित् भैरवः भैरवः कीदृशः मृत्युजित् भैरवः मृत्योरुत्तारयति अतएव मृत्युजित् और भरणात् प्रक्रियांडानां सभैरव इति स्मृतः कुलतत्वादि परिपाट्या मंडानि अंडानि ब्रह्म प्राकृत मायेय शाक्त इत्यादि अंडानां व्यापनेन भरणात् स्वात्मसात्कारात् भरणात् भैरवः मृत्युजित् मृत्युम उत्तरणात् मृत्योरुत्तरणात् मृत्योरुत्तारयेति अस्मात् मृत्युम उत्तारयति अतएव मृत्युजित् और प्रक्रियांडानां मायेय शाक्त मायेय प्राकृत इत्यादि अंडानां भरणात् व्यापनात् स्वात्मसात् करणात् भैरवः अतएव मृत्युजित् भैरवः एवमाद्या स्मृता मंत्रा सर्वे यमित तेजसः अधिकारं प्रकुर्वन्ति सर्वस्य जगतः प्रिये मोचयन्ति च संसारात् योजयन्ति परे शिवे मननत्राणधर्मित्वात् तेन मंत्राः इति स्मृताः। इदानीं मंत्र पदार्थं पुनः असकृतागतः इदानीमपि पुनः अस्य उल्लेखः क्रियते। एवं आद्या अकाराद्या ये मंत्राः सन्ति स्मृता मंत्राः सर्वे हि अमित तेजसा अकारादि मंत्राणाम् अत्यधिकं ते सर्वे येषाम् अप्रतिमम् अमितं मातुं दुष्करं तादृशं तेजः भवति। अधिकारं प्रकुर्वन्ति सर्वस्य जगतः प्रिये सर्वे जगति येषाम् अधिकारः भवति पुरागतः तर्हि एव भवति यतो हि साक्षात् परमेश्वरेण निर्मितः। मोचयन्ति संसारात् योजयन्ति परशिवे संसारात् मोचयन्ति और परम शिवे परशिव तत्वे योजयन्ति मननत्राणधर्मित्वात् मननात् मोचनात् योजनात् मननत्राणधर्मित्वात् मननेन ये त्राणं कुर्वन्ति मृत्युरोग इत्यादीनाम् अतएव एतेषां मंत्र इति नाम। एवं शब्दः प्रोक्तमन्त्रनाथं तद्वीर्यं च मृषति तेन प्रोक्ता अमृतेशाद्या प्राङ्निरूपितनीत्या च तद्वीर्यप्रधाना सर्वे मंत्राः अमृतम् अविनाशी परामृतसारं च तेजो येषाम्। तो ये अमृतेशाद्या ये मंत्राः सन्ति तद्वत् तद्वीर्यप्रधाना अन्ये ये पुरा आगतः यत् अमृतेश एतेषाम् अन्येषां मंत्राणाम् अपि येषु वीर्यादिकं मृत्युजितमन्त्रेणैव एतेषां वीर्यं भवति मंत्रशक्तिर्भवति अतएव अमृतम् अविनाशी परामृतसारं च तेजो येषाम्
अन्येषां मन्त्राणाम् अत एव चित्प्रकाशात्मत्वात् अधिकारं सृष्ट्यादि जगतः कुर्वन्ति। मुख्यतस्तु पाशमोचन शिवत्व व्यक्त्यात्मानुग्रह कृतो अतश्च निरुक्तस्थित्या मननत्राण धर्म योगात् मंत्रा उच्यन्ते। मोचयन्ति संसारात् योजयन्ति परेशिवे इत्यस्य व्याख्या जाता। इदानीं मननत्राण धर्म योगात् इति प्रसिद्धा उक्तिः अस्य निरुक्तिः नैरुक्तिको अर्थः मननात् यस्य मननात् त्राणं भवति मृत्यु इत्यादिना तस्य नाम मंत्र। तस्मात् सर्वगता मंत्रा सर्वदास्ते त्रितत्वजा शिवशक्त्यात्मरूपास्तु नित्यानुग्रहशालिना। अतएव मंत्राः सर्वगता भवन्ति। यथा मंत्राणां क्रमः उन्वनीमारभ्य और अकार पर्यन्तानां मंत्राणां सर्वव्यापकत्वं भवति। सर्वदास्ते तितत्वजाः शिव शक्ति और आत्मरूपत्वात् त्रिषु त्रिभिः तत्वत्रयेण ये उत्पन्नाः अतएव ते नित्यानुग्रहशालिनः सदैव अनुग्रह प्राधान्येन मंत्राः भवन्ति। वस्तुतस्तु शिवशक्ति प्रभावाश्च शिवत अशिवहारकाः शिवं प्रयच्छन्ति अशिवम् अपहरन्ति ज्ञातमात्रा हि फलदा भोगमोक्षप्रदायिनाः। मंत्राः ज्ञानेन मंत्राणां ज्ञानेनैव ते किं कुर्वन्ति फलं प्रयच्छन्ति साफल्यं प्राप्नुवन्ति भोगम् अपि प्रयच्छन्ति मोक्षं च प्रयच्छन्ति। यत्तेषां सर्ववेदित्वं सर्वशक्तित्वमेव च तत्शिवत्वं समाख्यातं शक्तित्वं सर्वकर्तृत्वा। मंत्राणां सर्ववेदित्वं सर्वशक्तित्वं शिवत्वं और सर्वकर्तृत्वं शक्तिता। मंत्रस्य मंत्रेषु यत् सर्ववेदित्वं सर्वज्ञत्वं भवति सर्वशक्तित्वं भवति इति मात्रम् अंशं शिवः और यत् सर्वकर्तृत्वं भवति तत् शक्त्यंशम्। सर्वानुग्रहकर्तृत्वं सर्वत्र फलदायकम् आत्मतत्त्वं तत्स्वरूपं त्रिविधं साधनं श्रुतं मंत्रो ध्यानं तथा मुद्रा साधनं शास्त्रचोदितम्। वस्य मंत्राणां साधनं मंत्र ध्यान मुद्रा इत्यादि प्रसंगः श्वः भविष्यति। ओम स्फटिकरजतवर्णं मौक्तिकीमक्षमालाम् अमृतकलशविद्यां ज्ञानमुद्रां कराग्रे दधतमुरगकक्षं चन्द्रचूडं त्रिनेत्रं विदतविविधभूषं दक्षिणामूर्तिमीडे। नारायण। प्रणम्यन्ते स्वामी। ये दक्षिणीयः सज्जनः नायाति कि नायाति केवि कृष्णन् वाग